हरिः ओम् इषेर्त्वोर्चेत्वा वायवस्थो वायवस्थदेवो वत्सविता प्रार्पय दुःश्रेष्ठतमाय कर्मणे हरिः ओम् हरिः ओम् अग्नाय हिवीदये गृह्णानो हव्यदादये निहोदासस्य परीषि हरिः ओम् हरिः ओम् सन्नो देवीरभिष्टय आपो भवन्तु पीतये संयोरभिस्रवन्दुनः हरिः ओम् हरिः ओम् ओमित्यग्रे व्याहरेद् नम यदि पश्चाद् नारायणायेत्युपरिष्ठाद् ओमित्येघाक्षरम् नम यदि द्वे अक्षरे नारायणायेदि पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरम् पदम् योग वै नारायणस्याष्टाक्षरम् पदमध्येति अणुवभ्रुवः सर्वमायुरेति विन्दते प्राजापत्यम् रायस्पोषङ्गौ पत्यम् ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुत इति एवं वेद इत्युपनिषत् अथ कर्माण्याचाराद्यानि गृह्यन्ते उदगेण पूर्वपक्षाः पुण्याहेषु कार्याणि यज्ञोपवीदिना प्रदक्षणम् इच्छामोहि महाभागुम् रघुवीरम् महाबलम् गजेन महदायान्तम् रामम् छत्रावृधाननम् सन्दृष्ट्वा शत्रुहन्तारम् महर्षीणाम् सुगावगम् बभूपगृष्ट्वा वैदेही भर्तारम् परिजस्वजे सर्वलोकशरण्याय राघवाय महात्मने निवेदयितुमाम् क्षिप्रम् विभीषणमुपस्थितम् दासामाविरभूस्सौरिस्मयमानमुखाम्भुजः पीताम्बरधरस्रग्भिः साक्षात् मन्मथमन्मतः वैकुण्ठेद परे लोके श्रिया सार्धम् जगत्पतिः आस्ते विष्णुरचिन्त्यात्मा भक्तैः भागवतैः सह ज्योतिम् स विष्णुर्भुवनानि विष्णुर्वनानि विष्णुर्गिरयो दिशश्च नद्यः समुद्राः सैव सर्वम् यदस्ति यन्नास्ति विप्रवर्य मायावी परमानन्दम् त्यक्त्वा वैकुण्ठमुत्तमम् स्वामि पुष्करणी धीरे रमया सगमोददे वेङ्कटाद्रिसमं स्थानम् ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति नमस्तस्मै वराहाय लीलयोद्धरदे महीम् पुरमद्य गतो यस्य मेरुक्कणगणायते फाल्गुणे मासि पूर्णायाम् उत्तरक्षेन्दुवासरे गोविन्दराजो भगवान् प्रादुराशीर्महामुने पद्मापद्मसरोमध्ये प्रसन्नवदने क्षण प्रादुराशीर्जगन्नाथम् पश्यन्ती प्रियदर्शन भोगिराजगिरिम् गत्वा स्वामि पुष्करणी दडे रमते रमयैकान्ते रमणीये श्रियपतिः सन्नाल् गुहयाम् मृन्दा सिंहासनमाम् इन्नाल् मरवडियाम् नील्कडल् எண்ணம் மனையாம் மணிவிளக்காம் பும்பட்டாம் புல்குமனையாம் திருமார்கரபு சொன்னால் உடையாம் இருந்தால் சிங்காசனமாம் என்னால் மரவடியாம் நீள் கடல்கள் எண்ணம் மனையாம் மணிவிளக்காம் பும்பட்டாம் புல்குமனையாம் திருமார்கரபு யதா புனசங்கரதாங்க கல்பகத்விஜாரவிந்தாங்குச வஜ்ரலாஞ்சனம் त्रिविक्रमत्वच्छरणाम् भुजद्वयम् अदीयमूर्धानमलङ्करिष्यति ॐ अखिलभुवनजन्मस्तेमभङ्गादलीले विनद विविधभूतव्रातरक्षैकदीक्षे श्रुतिशिरसि विदीप्ते ब्रह्मणि श्रीनिवासे भवतु मम परस्मिन् सेमुषी भक्तिरूपा परित्राणाय साधूनाम् विनाचाय च दुष्कृताम् धर्मसंस्थापनार्थाय सम्भवामि युगे युगे श्रीमाधवाङ्ग्रिजलजद्वय नित्यसेवा प्रेमाविलासय पराङ्कुशपादबद्धम् कामादिदोषकरमात्मपदाश्रुदानाम् रामानुजम् यतिपतिम् प्रणमामि मूर्धना शरणमुपगदानाम् मानवानाम् सुराणाम् अभयवरदमीशम् सच्चिदानन्दरूपम् दिनकरशतकोटिप्रज्ञकोठीररत्नम् विदिललितपदाब्जम् भावये श्रीनिवासम् आदिदेव जगन्नाथ पुराणपुरुषोत्तम अनन्ददेव देवेशा नमस्ते गरुडध्वज श्रीनगर्याम् महापुर्याम् ताम्रभर्णुत्तरे दडे तिन्त्रिणीमूलधाम्ने श्रीषठकोपायमङ्गलम् विश्वाराजित वेङ्कटेश वरद श्रीमन् दयावारिदे स्वामिन् अद्भुतचर्यवागममिदम् पञ्चाङ्गमागर्ण्यताम्
ಸೌಮುಖ್ಯಾತ್ಮಮದೀಯಸನ್ನಿಧಿ ಭವಂ ಯಶೃಣ್ವದಾಂ ದೇಹಿನಾಂ ಆರೋಗ್ಯಾದಿ ಮಮೋಘ ಸಂಬಧು ವಯೇ ಕುರ್ವಂತಿ ಸರ್ವೇ ಗ್ರಹಾಃ ಅತ್ಯೋದಯ ಶೃಣುದ ಮಾರ್ತಾಂಡ ಮಂಡಲೋದಯಾದಿ ಸ್ವಸ್ತಿ ಶ್ರೀಚಾಂದ್ರಮಾಣೇನ ಶ್ರೀ ವಿಕಾರಿನಾಮ ಸಂವತ್ಸರಃ ಉತ್ತರಾಯಣೇ ವಸಂತ ಋತುಃ ಚೈತ್ರ ಮಾಸಃ ಆಂಗ್ಲ ಸಂವತ್ಸರಂ 2019 నేడు ఏప్రిల్ నెల 15వ తేదీ చిత్ర నెల 2వ తేదీ సోమవారము ఏకాదశి 48-55 మఖా నక్షత్రము 48-45 గండన్నామయోగము 43-27 వణిజీకరణము 21-57 సర్వ ఏకాదశి తిరుపతి శ్రీ కోదండరామస్వామి వారి కళ్యాణోత్సవం వాల్మీకిపురం శ్రీ పట్టాభిరామస్వామి వారి గరుడోత్సవం భోగ్యం 4-23 రేపటి దినము ఏప్రిల్ నెల 16వ తేదీ చిత్ర నెల 3వ తేదీ మంగళవారము ద్వాదశి 42-55 బుప్ప నక్షత్రము 44-40 వృద్ధి నామయోగము 35-43 భవగరణము 15-55 తిరుపతి శ్రీ కోదండరామస్వామి వారి పట్టాభిషేకము తిరుపతి శ్రీ గోవిందరాజస్వామి వారి బుక్కోత్సవారంభము భోగ్యం 4-14 పునఃశ్రవణము నేడు ఏప్రిల్ నెల 15వ తేదీ చిత్ర నెల 2వ తేదీ సోమవారము ఏకాదశి 48-55 మఖా నక్షత్రము 48-45 గండన్నామయోగము 43-27 వణిజీకరణము 21-57 సర్వ ఏకాదశి తిరుపతి శ్రీ కోదండరామస్వామి వారి కళ్యాణోత్సవం వాల్మీకిపురం శ్రీ పట్టాభిరామస్వామి వారి గరుడోత్సవం భోగ్యం 4-23 కాళే వర్షదు పర్జన్య పృథివీ సస్యశాలిని తేషోయం క్షోభరహితో బ్రాహ్మణా సంతు నిర్భయా స్వస్తి ప్రజాభ్య పరిపాలయంతాం ఆర్యేణ మార్గేణ మహిం మహీసా గో బ్రాహ్మణేభ్య శుభమస్తు నిత్యం లోకా సమస్త సుఖినో భవంతు. తిరుమల దేవస్థానం అన్నటి దినము 14-4